Chapter 17, Sloka 2. Shri Bhagavan Uvacha. Shri Bhagavan Uvacha. Shri Bhagavan Uvacha. Trividha bhavati shraddha. Trividha bhavati shraddha. Trividha bhavati shraddha. Dehinam sashvabhavaja. Dehinam sashvabhavaja. देहिनां साश्वभावजा श्रीभगवान् उवाच त्रिविधा भवति श्रद्धा देहिनां साश्वभावजा श्रीभगवान् उवाच त्रिविधा भवति श्रद्धा देहिनां साश्वभावजा श्रीभगवान् उवाच त्रिविधा भवति श्रद्धा देहिनां साश्वभावजा श्री भगवान् उवाच त्रिविधा भवति श्रद्धा देहिनां साश्वभावजा श्री भगवान् उवाच त्रिविधा भवति श्रद्धा देहिनां साश्वभावजा सात्विकी राजसी चैव सात्विकी राजसी चैव सात्विकी राजसी चैव तामसी चेति तां शृणु तामसी चेति तां शृणु तामसी चेति तां शृणु सात्विकी राजसी चैव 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 तामसी चेति तां शृणु श्री भगवान् उवाच त्रिविधा भवति श्रद्धा देहिनां साश्वभावजा सात्विकी राजसी चैव तामसी चेति तां शृणु. Please like and share this video because you could be instrumental in helping someone around the world recite the Srimad Bhagavad Gita, thereby helping them to have a life of unending opulence, victory and prosperity. This is mentioned in chapter 18, Sloka 78. Yes, don't forget to buy my book, Leadership Can Be Child's Play. Namaste.